वार्तावली वीक्षकेभ्यः नमः। अद्य वार्तावल्याः साक्षात्कारक्रमे कश्चन विशिष्टः अतिथिः अस्मत्समक्षं समुपस्थितः, यः तत्र शिक्षाशास्त्रविषये विशेषज्ञत्वं भजते। अतः राष्ट्रपतिशिक्षकपुरस्कारोपलब्धिक्रमे नाम उच्चशिक्षायां संस्कृतशिक्षकः कथं विशिष्टं प्रदर्शनं कर्तुमर्हति, तावत् एतस्यां दिशि अपि तत्र किमपि नवीनम् उद्भावितम्। असौ अस्ति अत्र उपस्थितः प्रोफेसर् नीलाभतिवर्यः महोदय, नमस्कारः। धन्यवादः। मम प्रश्नः तत्र प्रथमः एषः एव, आधुनिकप्रविधीनां प्रयोगद्वारा वस्तुतः नाम संस्कृतशिक्षणस्य तत्र उद्देश्यं यदस्ति तद् इतोपि नाम प्रसृतं भवेत्। एतदर्थं नाम तत्र सर्वकारद्वारा नाम प्रशासनद्वारा अथवा नाम भवादृशैः विशेषज्ञैः किं किं क्रियमाणमस्ति, नाम आधुनिकप्रविधीनां विशिष्य प्रयोगः ते शिक्षकाः कुर्वन्तु। सत्यमेव, इदानीं प्रौद्योगिक्याः युगः अस्ति, प्रविधेः युगः अस्ति। कृत्रिमबुद्धिमत्ता, आर्टिफिशियल् इंटेलिजेंस सर्वत्र चलति। ततः पूर्वं यदि पश्यामः चेत् आभासीयवास्तविकता, वर्चुवल् रियलिटी इत्यस्यापि कालः, संवर्धितवास्तविकता, आग्मेण्टेड् रियलिटी इत्यस्यापि कालः, ब्लॉक चेन टेक्नोलॉजी, एतत् सर्वमपि इदानीं संस्कृतशिक्षणे अपि आगच्छति। अस्माभिः एकः प्रयत्नः कृतः, अनुसन्धान समये एव कृतः, शोधछात्रैः सह मिलित्वा, यत् कथम् इदानीं छात्राः, बालकाः प्रायः कक्षायां यदि वयं तथा रटनं कारयामः तीत अन्ति सीत चेत् इदानीं तथा रुचिः न भवति। प्रायः छात्राः मोबैल् मध्ये क्रीडां तद् बहु तेषां बहव्यः क्रीडाः सन्ति, ते क्रीडन्ति। अतः अस्माभिः क्रीडा एव निर्मिता संस्कृतपाठनाय। धात्वानन्दः इति नाम्ना एका क्रीडा निर्मिता, एंड्रॉइड गेम ऐप् इति। गेम द्वारा से डाउनलोड करोतु, क्रीडा मध्ये एव तस्य सर्वं धातुरूपाणां स्मरणं भवितुम् अर्हति। इदानीं सन्धिनिमित्तं तत्र 18 परियोजनायां तत् क्रीडा निर्माणस्य कार्यं प्रचलति। तदा अन्यद् मया उक्तं वर्चुवल् रियलिटी। वर्चुवल रियलिटी एक बहु उत्तम पद्धति भवति। वयं संस्कृते पाठयामः, प्रायः विद्यालयेषु अपि पाठ्यते यत् एतद् नगरं वा कश्चन दुर्गः वा, तादृशानां स्थानानां शिक्षणं यदा भवति तदा केवलं चित्रदर्शनेन अथवा शाम्पट्टचित्ररचनया इदानीं तथा युगः नास्ति। छात्रस्य तथा आभासः स्यात् यद् अहं तस्मिन् स्थाने एव अस्मि। तदर्थं वर्चुवल रियलिटी मटेरियल, VR मटेरियल आवश्यकम्। यदि VR निमित्तं वयं तत् इदानीं निर्माणं कुर्वन्तः स्मः। तत् एकं परियोजनारूपेण तत् कार्यमपि प्रचलति। तो अग्रे AI मध्ये अपि कार्यं करणीयमेव अस्ति। तत्रापि संस्कृतक्षेत्रे विश्वविद्यालयेन तत्र अस्माकं विश्वविद्यालयेन तत्र कार्यं क्रियते एव। और टेक्नोलॉजी माध्यमेन संस्कृतशिक्षणं सरलम् एवं रुचिकरम् एवं ग्राह्यम् अपि भवेत्। भवान् तु साम्प्रतं केन्द्रीय संस्कृत विश्वविद्यालयस्य नासिक परिसरस्य तत्र निदेशकत्वमपि भजते। मन्ये तत्र भवदीयं नेतृत्वम् अवाप्य तत्र शिक्षाशास्त्रस्य विशेषतः प्रसृतिः स्यादेव, परन्तु अन्येषामपि शास्त्राणाम् एवं विधानाम् उपक्रमाणां नाम प्रविधीनामपि उपयोगः अथवा कथञ्चित् तस्य नाम तत्र तस्य परिसरस्य लक्ष्यं नाम उत्कृष्टम् इतोपि भवेत्। तदर्थं किं किं भवता विचिन्त्यमानं क्रियमाणं वा? अस्माकं केन्द्रीय संस्कृत विश्वविद्यालयस्य नासिक परिसरः नूतनतमः परिसरः। अयं परिसरः 14 वा 12 एव परिसरः। इदानीं मुम्बै परिसरः समाप्तः, नासिक परिसरः उद्घाटितः महाराष्ट्रे। चेत् अत्र राष्ट्रीयशिक्षानीतिः यदा आगता, तो राष्ट्रीयशिक्षानीतौ उल्लिखितम् अस्ति तत्र यत् संस्कृतविश्वविद्यालयाः अपि बहुविषयकविश्वविद्यालयरूपेण परिणताः भवेयुः। अब बहुविषयक मल्टी डिसिप्लिनरी अप्रोच स्यात्। इदानीं यथा साहित्यस्य शिक्षणं भवति चेत् छात्राः साहित्यं पठन्ति, तत् लक्षणग्रन्थः लक्ष्यग्रन्थाः वा तथा पठन्ति। अस्माकं चिन्तनं वर्तते नासिक परिसरम् उद्दिश्य, विशिष्य अस्माकं कुलपतिवर्याणां मार्गदर्शनं तथा अस्ति एव, यत् मल्टी डिसिप्लिनरी कोर्सेस्, साहित्यं यदा कश्चन पठति संस्कृत साहित्यं सः पठति, तस्य ग्रीक अथवा लैटिन तत्रापि स्यात् अध्ययनं। तो 4 इयर ग्रेजुएशन अस्माभिः साहित्य मध्ये यत् चाल्यते नासिक परिसरे, तत्र संस्कृत साहित्यं, ग्रीक अथवा लैटिन साहित्यमपि सः पठति, अनुवादमपि तत्र पठिष्यति, तत्र ट्रांसलेशन स्टडीज अपि सः पठिष्यति इत्युक्ते। तत्र व्याकरणं यदि कश्चन पठति चेत् व्याकरणशास्त्रं, लेक्सिकोग्राफी, तत्र लिंग्विस्टिक, कंप्यूटेशनल लिंग्विस्टिक
एतत् सर्वं केवलं ग्रेजुएशन् मध्ये एव स्नातकस्तरे एव व्याकरणशास्त्रे सर्वेषु परिसरेषु न समानीति? नासिक परिसरे एवं नासिक परिसरः तत्र राष्ट्रीयशिक्षानीतौ यद् उल्लिखितं तस्य विशिष्य प्रयोगनिमित्तं वर्तते। अस्तु तथा प्रयोगः यदि कश्चन वेदः पठति चेत् वेदेन सह स इवेण्ट् मैनेजमेण्ट् अपि पठिष्यति। यज्ञः कारणीयः लक्षचण्डी इति यज्ञः कारणीयः इवेण्ट् अस्ति, तो इवेण्ट् मैनेजमेण्ट् अपि सः जानीयात् विद्वान्। सर्वे तथा विद्वांसः भवन्ति इति न, किन्तु ये तत्र स्नातकोत्तरं वा स्नातकं कुर्वन्ति तेषां वृत्तिः अपि स्यात्। अतः तत्र शास्त्रेण सह कौशलस्य अपि संयोजनं नासिक परिसरे, अतः मल्टीडिसिप्लिनरी। तत्र बीएससी इन संस्कृत अस्माभिः आरभ्यते। अस्तु, इदानीं तत्र अस्माभिः प्राक्शास्त्रीस्तरे अपि विज्ञानं, गणितं, रसायनशास्त्रं, भौतिकशास्त्रं सर्वं शास्त्रैः सह संयुज्य तत्र आरब्धम्। एकः नूतनः पाठ्यक्रमः नासिक परिसरे अस्माभिः आरब्धः, यत् सिविल् सेवा इति एकं क्षेत्रम् अस्ति। यथा लखनौ परिसरे अपि तद् नासिक परिसरे अपि इदानीम् अस्माभिः आरब्धः। द्वितीयः परिसरः यत्र BA सिविल् सर्विसेस्, BA संस्कृत एण्ड् सिविल् सर्विसेस्, तथा इदानीं तत्र प्रयोगपक्षः तत्र 1/4 एकड़ भूमिः अपि महाराष्ट्रशासनेन दत्ता अस्ति। अतः भव्यं दिव्यं परिसरः। पुनश्च एकः तत्र महत्त्वपूर्णा योजना तत्रत्य अस्ति, आयुर्वेदविषयः। अस्तु, आयुर्वेदविषये ये BA MS कुर्वन्ति प्रायः आङ्ग्लमाध्यमेन चरकं पठन्ति, सुश्रुतं वा पठन्ति। सर्वम् आयुर्वेदस्य मूलं संस्कृते एव, अतः तस्य तत् एवं नास्ति यत् आङ्ग्लमध्ये पठन्ति चेत् ज्ञातुं न शक्यते, किन्तु यत् मूलतत्त्वं तदर्थं मूलभाषा आवश्यकी। यतो हि अनुवादः तु केवलम् अनुवादकेन यः अर्थः लिखितः तदेव पठितुं शक्यते। अतः सर्वकारेण 7.5 वर्षीयः कश्चन पाठ्यक्रमः कर्तुम् अनुमति दत्ता। केन्द्रीय संस्कृत विश्वविद्यालये तदर्थम् एजेन्सी अभिकरणरूपेण तत्र कार्यं करिष्यति। आयुर्वेद गुरुकुलम् इति योजना भारत सर्वकारस्य, तत्र अधिसूचना अपि आगता, गजेट् नोटिफिकेशन् अपि तस्य जातमेव अस्ति। तत्र प्रथम आयुर्वेद गुरुकुल नासिक परिसरे भविष्यति। अस्तु, बहु सम्यक्। तर्हि मन्ये तत्र भवदीय वचांसि श्रुत्वा येऽपि संस्कृतप्रियाः ये सन्ति ते, अथवा शिक्षाशास्त्रप्रियाः येऽपि सन्ति ते, नाम सर्वे शिक्षकाः एव, नाम ते प्रेरिताः भूत्वा किमपि नूतनं ज्ञातवन्तः स्युः इति अहं भावयामि। तावत् दर्शकपक्षतः अथ नाम वार्तावलीगणपक्षतः च अहम् अत्र भवते धन्यवादान् समर्पयामि, नमश्च करोमि। धन्यवादः।